श्रीविष्णोरष्टनामस्तोत्रम् श्रीगणेशाय नमः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढ़ा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव
मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गंगायां मरणं चैव
दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्म विद्या प्रबोधस्य तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव
मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रबोधस्य तस्मात् नित्यं पठेन् नरः इति श्री विष्णोरष्टनाम स्तोत्रम् श्री नारायणार्पणमस्तु। ओम श्री नारायणाय नमः।